दशकं 98 यस्मिन्नेतत् विभातं यत इदमभवद्येन चेदं ययेतत् योऽस्मादुत्तीर्णरूपः खलु सकलमिदं भासितं यस्य भासा यो वाचां दूरदूरे पुनरपि मनसा यस्य देवा मुनीन्द्राः नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते। श्री गुरुवायूरप्प शरणम्। जन्मातो कर्म नाम स्फुटमिह गुणदोषादिकं वा न यस्मिन् लोकानामूतये यः स्वयमनुभजते तानि मायानुसारी बिभ्रत्शक्तिरूपोऽपि च बहुतररूपो भात्यद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। श्री गुरुवायूरप्प शरणम्। नो तिर्यञ्चन्न मर्त्यं न च सुरमसुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्मजातिं गुणमपि सदसद्वाहुः शिष्टं यत्स्यान्निषेधे सति निगमशतैः लक्षणावृत्तितस्तत् कृच्छ्रेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते। श्री गुरुवायूरप्प शरणम्। मायायां बिम्बितस्त्वं सृजसि महदहङ्कार तन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैरपि सकलजगत् स्वप्नसङ्कल्पकल्पं भूयः संहृत्य सर्वं कपटैव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। श्री गुरुवायूरप्प शरणम्। शब्दब्रह्मेति कर्मेति अणुरिति भगवन् कालयित्यालपन्ति त्वामेकं वितुं सकलमयतया सर्वथा कल्प्यमानं वेदान्तेर्यत्तु गीतं पुरुषपरश्चिदात्माभिधं तत्तु तत्त्वं प्रेक्षामात्रेण मूलप्रकृतिविकृतिकृत कृष्ण तस्मै नमस्ते। शरणम्। सत्त्वेन सत्तया वा न च खलु सदसत्त्वेन निर्वाच्य रूपा दत्ते यासौ अविद्या गुणपणिमतिवद्विश्वदृश्यावभासं विद्या त्वं सैव याता श्रुतिवचनलवैः यत्कृपास्यन्दलाभे संसारारण्यसद्यसृटनपरुषतामेति तस्मै नमस्ते। श्री गुरुवायूरप्प शरणम्। भूषासु स्वर्णवद्वा जगति घटरावादिके मृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरति तदधुनाप्यद्वितीयं वपुस्ते स्वप्नद्रष्टुप्रबोधे तिमिरलयविदौ जीर्णरज्जोश्च यद्वद्लभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते। श्री गुरुवायूरप्प शरणम्। यद्भीत्यादेति सूर्यः दगति च दहनो वाति वायुस्तथान्ये यद्भीताः पद्मजाद्याः पुनरुचितबलीनाहरन्तेऽनुकालम् येनैवारोपिताः प्राङ्निजपदमपि ते चावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कुर्मः प्रणामम्। श्री गुरुवायूरप्प शरणम्। त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यं श्रीशानाम् ऐक्यरूपं त्रिभिरपि निगमैः गीयमानस्वरूपं त्रिस्रोवस्ताविदं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिभिरगमनिशं योगभेदैर्भजे त्वाम्। श्री गुरुवायूरप्प शरणम्। सत्यं शुद्धं विबुद्धं
जयति तव वपुर्नित्यमुक्तं नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिलगुणगणव्यञ्जनाधारभूतं निर्मूलं निर्मलं तन्निरवधिमहिमोल्लासि निर्लीनमन्तः निस्सङ्गानां मुनीनां निरुपमपरमानन्दसान्द्रप्रकाशम् श्री गुरुवायूरप्पा शरणम्। दुर्वारं द्वादशारं त्रिशतपरिमिलत् षष्टिपर्वाभिवीतं सम्भ्राम्य क्रूरवेगं क्षणमनुजगता छिद्य सन्धावं चक्रं ते कालरूपं व्यथयतु न तु मां त्वत्पदैकावलम्बं विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौघात्। श्री गुरुवायूरप्पा शरणं। श्री हरे नमः। नारायण किल गुरो भगवन् नमस्ते।